अदौ ब्रह्म हरिर्मध्ये शान्ते देव सदा शिवः शिवः मूर्तित्रयस्वरूपाय दत्तात्रेयायते नमः भूतप्रेतपि यस्य स्मरणमात्रतः दूरादेव पलायन्ते दत्तात्रेयम् नमामितम् यन्नामस्मरणार्णुनां पापम् तापं च नश्यति भीतिग्रहार्थिदुःस्वप्नं नमामि नमामितम् दत्तात्रेयं महात्मानम् वरदं भक्तवत्सलम् प्रपन्नार्तिहरं वन्दे स्मर् तृगामी सनोवतु दीनबन्धुं कृपासिन्धुं सर्वकारणकारणम् सर्वरक्षाकरं वन्दे स्मर्तृगामी सनोवतु शरणागतदीनार्त परित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी स नो सर्वा दारं दारं देवं सर्वमङ्गलमङ्गलम् मंगना सर्वक्लेशहरं दे वश स्मर्तृगामी सनो ब्रह्मण्यं धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी सनोवतो शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः पप्रशमनं वन्दे स्मर्तृगामी सनो मतु सर्वरोगप्रशमनं विपदुद्धरणं वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धघ्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मर्तृगामी स जयलाभयस्य कामाय सः काम धातुर्दत्तस्य यस्तवम् प्रपठेत् सुकृती भवेत् अनन्तसंसार समुद्रतारा नौकायिताभ्यां गुरुभक्तिदाभ्याभ्यां गुरुभक्तिदं वैराग्यसाम्राज्यदपूजनाभ्यां पूज्य नमो नमः श्री गुरुपादुकाभ्या गुरुपादुत्काव्यं कवित्ववारासि निकराभ्याकराभ्यां दौर्भा बुधमालिकाभ्यालिकाभ्याम् दूरीकृतानम्रविपत्ततिभ्यां नमो नमः श्री गुरुपादुकाभ्या नतायो श्रीपतितां समीयुः कदाचिदप्यासुदरिद्रवर्याः मुकाच्रवाचस्पतिताचस्पति हिताभ्यां नमो नमः श्री गुरुपादुकाभ्यान्दा नालीकनीकाशपदहृताभ्या नानाविमोहादि वारिकाभ्या वारिकाभ्या समज्जनाभीष्टतति प्रदाभ्यां नमो नमः श्रीरूपादुकाभ्या नम व्रजरत्नकांति, सरिद्विराजशतन्यकाभ्यां नृपत्वादाभ्यां न त लोकपङ्कते नमो नमः श्री नमो पादुकाभ्या पापान्धकारार्क परम्पराभ्या या हीन्द्र खगेस्रराभ्याम् जाड्याभिसंशोषणावाडवाभ्याम् नमो नमः श्री गुरुपादुकाभ्यामादिषक्करपदवैभवाभ्याम्

स्वाहा सहायाक्षधुरन्धराभ्या स्वान्ताच्छ भावप्रदपूजनाभ्याम् नमो नमः श्री गुरुपादुकाभ्या कामादिसर्पवज्रगारुणाभ्याम् विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां द्रुतमोक्षदाभ्या नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो श्री गुरुपादुकाभ्या दृस्फोटककुष्ठादिमहामारि विशोचिका विगाचि नस्यन्ये पिरोगाच्य दत्ताद्रेयम् मितम् दत्तात्रयम् सर्पवृच्छिकदस्थानाम् सर्पवृच्छिकुशार्तानां शरीरणा शरीरिणा यन्नामस्यान्तितं शीघ्रं दश्री दत्तात्रेयं दत्तात्रमामितम् त्रिविधोत्पातशमनं विविधारिष्टनाशनं विविधदायन्नामक्रूरभीतिघ्नम् क्रूरभीति क्रूर दत्तात्रेयं दत्ता मात्रेरं नमामितम् वैरादिकृतमन्त्राधीत्रादिप्रयोगायस्य बैरादि कीर्तनात् कीर्तन न स्यान्ति ग्रहपीडाच्छन्ति दत्तात्रे दत्तात्रेयम् नमामि सचिदानन्दरूपाय शिवाय परमात्मने नमो वेदान्तवेद्याय गुरवे बुद्धिसाक्षिणे अखण्डमण्डलाकारं व्याप्तं येन चराचरम् तत्परं दर्शितं येन तस्मै श्री गुरवे अज्ञानेनाहिनाग्रस्ता चिकित्सकः विद्यास्वरूपो भगवान् तस्मै श्री गुरवे नमः गुकारश्चान्धकारस्तु गुरुकारस्तन्निरोधकः अन्धकारविनासि गुरुरित्यभिधीयते विना गुरुरित्यभिधीयते ओ दिगम्बराय विद्महे अवधूताय धीमहिमहि अत्रिपुत्राय विद्महे ज्ञानदात्रे च धीमहि तन्नो दत्तः प्रचोदयात् నా వీడియో నచ్చితే లైక్ చేయండి సబ్స్క్రైబ్ చేసుకుని వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి